पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाद्यैः केदारमीशं शिवमेकमीडे केदारमीशं शिवमेकमीडे सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकम् आशुनाशं प्रयाति तं त्र्यम्बकम् ईशमीडे प्रयाति तं त्र्यम्बकम् ईशमीडे सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्यै श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि रामेश्वराख्यं नियतं नमामि यं डाकिनी शाकिनिका समाजैः निषेव्यमानं पिशिताशनैश्च सदैव भीमादि पदप्रसिद्धं तं शङ्करं भक्तहितं नमामि तं शङ्करं भक्तहितं नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दम्